ननु ममापि तयेव भविष्यन्ति एன்ற ग्रन्थ तत्र सहिताः स्फोटम् अभिव्यञ्जन्ति इति भवतां मतेभ्यः संस्काराः स्वीकर्तव्याः। तत्र पूर्वपक्षी वदति ननु ममापि तयेव भविष्यन्ति इति। स्मृतिहेतुत्वेन ये संस्काराः उच्यन्ते प्रसिद्धाः सन्ति ते एव संस्काराः अस्माभिः स्फोट अभिव्यञ्जकत्वेन स्वीक्रियन्ते। तर्हि अस्माकं मते किं गौरवम् इति पृच्छति। तत्र सिद्धान्ती वदति न तेषां स्मृतेः अन्यत्र व्यापारात् तेषां भवता स्वीकृतानां संस्काराणां स्मृतेः अन्यत्र स्मृतिभिन्न विषये व्यापारः भवति। अन्यत्र अव्यापारात् इति पाठः अस्ति। अन्यत्र अव्यापारात् समीचीनं। स्मृतेः अन्यत्र अव्यापारात् तेषां संस्काराणां प्रसिद्धानां संस्काराणां स्मृतेः अन्यत्र स्मृतिभिन्न विषये व्यापारः न भवति। तर्हि तेषां नाम प्रसिद्धानां संस्काराणाम् इत्यर्थः। मत्पक्षे तु स्मृतिमेव जनयन्तः अर्थप्रतिपत्तिं संस्काराः जनयन्ति। अस्माकं पक्षे वर्णाः क्रमेण ज्ञाताः भवन्ति। तत्तद्वर्णानुभवजनिताः संस्काराः ते संस्काराः सहिताः सन्तः स्मृतिं जनयन्ति। स्मृतिं जनयन्ति। कां स्मृतिं जनयन्ति? पदस्मृतिं जनयन्ति। तावद्वर्णविषयक स्मरणं जनयन्ति। क्रमिक तावद्वर्णविषयक स्मरणं जनयन्ति। तेन स्मरणेन अर्थप्रतिपत्तिः अर्थप्रतिपत्तिर्भवति। प्रतिपत्तिर्नाम ज्ञानं। तथैव अत्र निरूप्यते। तथा हि प्रत्येकवर्ण अनुभव भावितैः नाम जन्यैः इत्यर्थः। प्रत्येक अनुभव जन्यैः संस्कारैः वर्णगोचरा एका स्मृतिः जायते। संहत्य सर्ववर्णगोचरा एका स्मृतिः जन्यते। तस्यांच युगपत् अवभासमाना वर्णा तस्यां स्मृतौ युगपत् गकार औकार विसर्जनीयाः वर्णाः विनैव संस्कारान्तरेण अन्येन संस्कारान्तरेण विना संहत्य अर्थप्रत्ययं जनयन्ति। पुनः संस्कारान्तरं नापेक्षितम्। युगपत् अवभासमानाः वर्णाः स्मर्यमाणाः वर्णाः तादृशस्मरणं प्रति पूर्वानुभवजन्य संस्कारः कारणम् इति। भवतः पक्षे एवं न भवति। कथम् इति चेत् नादा हि न ज्ञायमानतया तत् श्रावणम् इत्युच्यते। नादाः ध्वनयः श्रोत्रजन्य प्रत्यक्ष विषयाः न भवन्ति। नादाः ते तावत् नादाः न ज्ञायमानतया स्फोटं व्यञ्जयन्ति। भवतां पक्षे अश्रावणत्वात् अगृहीतत्वात् तत्र नादानां ग्रहणमेव नास्ति चेत् स्मरणस्य का प्रसक्तिः? अनुभवः एव नास्ति चेत् स्मरणस्य का प्रसक्तिः? अगृहीतत्वादेव च न स्मर्यमाणानां व्यञ्जकत्वम्। अगृहीतत्वादेव न स्मर्यमाणानां व्यञ्जकत्वम्। येन वर्णवत् स्मर्यमाणाः कार्यं कुर्वन्ति इत्युच्येत। यथा नादानाम् इत्यर्थः भवति। स्मर्यमाणानां नादानां उत वर्णानाम् एवं स्मर्यमाणानां नादानां न व्यञ्जकत्वम्। स्मर्यमाणाः नादाः स्फोट अभिव्यञ्जकाः इति भवता वक्तुं न शक्यते। येन वर्णवत् स्मर्यमाणाः कार्यं कुर्वन्ति इत्युच्येत। सत्तया हि ते श्रोत्रसंस्कारं कुर्वन्तः शब्दं व्यञ्जयन्ति। ते नादाः सत्तया श्रोत्रसंस्कारं कुर्वन्ति शब्दं व्यञ्जयन्ति। न च युगपत् सत्ता अस्ति क्रमवर्तित्वात्। युगपत् ध्वनीनां सत्ता नास्ति। क्रमेण किल ध्वनयः भवन्ति। अत्र गौः इति शब्दः वर्तते। एते वर्णाः इति वयं वदामः। वैयाकरणास्तु नादाः एते इति वदन्ति। तेषां युगपत् सत्ता नास्ति ध्वनीनां।
क्रमवर्तित्वात् अतः संस्कारद्वारमेव साहित्यं भवतापि वक्तव्यम् इति संस्कारान्तरकल्पनं भवतां मते अवश्यं स्वीक्रियते। संस्कारान्तरकल्पनं भवतां मते अवश्यं स्वीक्रियते, स्वीकर्तव्यम्। अवगतं वा? तत्र कश्चन अंशः, ध्वनयः नादाः न ज्ञायमानतया स्फोटं व्यञ्जयन्ति इति पङ्क्तिरस्ति। कोऽर्थः? वैयाकरणमते शब्दाः गृह्यमाणाः स्फोट अभिव्यञ्जकाः इति न स्वीकृतम्। एते ध्वनयः नादाः गकारादिरूपाः सत्तया एव शब्दतत्त्वम् अभिव्यञ्जयन्ति। ध्वनिरेव नादवचनं। ध्वनिः नादः पर्यायपदम्। ध्वनिः नादः अत्र गकारादिवर्णाः इति अस्माभिः ये उच्यन्ते ते एव तैः ध्वनिशब्देन उच्यन्ते। तेषां तु सत्तया अभिव्यञ्जकत्वम् इति स्वीक्रियते। यथा प्रदीपः अभिव्यञ्जकः, प्रदीपः घटस्य अभिव्यञ्जकः। प्रदीपस्य ज्ञानं नापेक्षितं, प्रदीपः अस्ति चेत् घटः दृश्यते चक्षुषा इति। अथ मतम् एतावता किम् उक्तम्? भवतां मतेऽपि संस्कारान्तरं स्वीकर्तव्यमेव इति उक्तम्। सत्यं न स्मृतिहेतुभिः स्फोटाभिव्यक्तिः। संस्कारान्तरं नाम स्मृतिहेतवः संस्काराः भिन्नाः, ते तु अनुभवजन्याः संस्काराः। स्मृतिहेतवः संस्कारास्तु अनुभवजन्याः संस्काराः। भवतां मते स्वीकर्तव्याः संस्काराः भिन्नाः। ध्वनीनां क्रमवर्तित्वात् एकैकध्वनि नाशे सति एकैकध्वनि गकारस्य नाशः, औकारस्य नाशः। एते तु न वर्णाः किल भवतां मते। एकैकस्य ध्वनेः नाशे सति किं तत्र अवशिष्टं भवति? एकैकस्य ध्वनेः नाशे सति तत् संस्काराः सन्ति इति वक्तव्यम्। परन्तु एते संस्काराः अनुभवजन्याः न, सत्तया ध्वनिजन्याः एते संस्काराः। एवञ्च स्मृतिहेतवः ये संस्काराः तत्संस्कारविलक्षणाः एते संस्काराः भवन्ति इति। सत्यं न स्मृतिहेतुभिः स्फोटाभिव्यक्तिः। ये तु वर्णोपलब्धिहेतवः नादजन्याः श्रोत्रगताः संस्काराः तैरेव वर्णानामेव स्फोटाभिव्यक्तिर्भविष्यति। किं संस्कारान्तरकल्पनया? इदं सर्वं वार्तिके प्रपञ्चितं वर्तते। अत्यन्तं सरलतया अयं तत्र उत्पादयति। कथम् इति चेत् स्मृतिहेतवः संस्काराः स्फोट अभिव्यञ्जकाः न, ते संस्काराः भिन्नाः एव। तथापि अस्माकं मते गौरवं नास्ति। कुतः इति चेत् सिद्धान्ति मते वर्णाः नित्याः। मीमांसकमते वर्णानाम् अभिव्यक्तिं प्रति हेतुभूताः श्रोत्रगताः संस्काराः भवन्ति। वर्णानाम् अभिव्यक्तिं प्रति हेतुभूताः श्रोत्रगताः संस्काराः भवन्ति। श्रोत्रगता नाम कोऽर्थः? वदामि। श्रोत्रे पश्यन्तु, वर्णास्तु नित्याः, परन्तु ते वर्णाः गकार औकार विसर्जनीयाः वर्णाः क्रमेण अभिव्यज्यन्ते। कुतः? वर्णाः नित्याः किल। अभिव्यक्तिः क्रमिका कथं भवति इति चेत् अभिव्यक्तेः क्रमिकत्वं वर्णोपलब्धि, तत्र वर्णानां क्रमेण या उपलब्धिर्भवति ताम् उपलब्धिं प्रति श्रोत्रसंस्कारः कारणं। श्रोत्रे कश्चन संस्कारः वर्तते। अनेन संस्कारेण प्रथमं गकारः उपलभ्यते, द्वितीयसंस्कारेण औकारः उपलभ्यते, तृतीयसंस्कारेण विसर्जनीयः उपलभ्यते क्रमेण। अयं संस्कारः कथं जायते इति चेत् नादेन जायते, ध्वनिना जायते। ध्वनिस्तु अपेक्षितः एव। अवगम्यते वा? ध्वनिः नाम
तत्र नादः इत्युच्यते किल व्यञ्जकत्वं तत्र ध्वनिभिः नादैः श्रोत्रस्य संस्कारः भवति येन क्रमेण श्रोत्रं संस्क्रियते तेन क्रमेण वर्णानाम् उपलब्धिर्भवति वर्णास्तु नित्या एव एकम् उदाहरणं वदामि वा अस्माकं हस्ते दण्डदीपः भवति अन्धकारे पश्यामः प्रथमतः एकं वस्तु प्रति दण्डदीपं प्रदर्शयामः तद्वस्तु ज्ञायते अनन्तरं द्वितीयवस्तु प्रति प्रदर्शयामः तद्वस्तु ज्ञायते तानि वस्तूनि तत्र स्थिराण्येव तत्र दण्डदीपेन क्रमेण तानि वस्तूनि अभिव्यञ्जन्ते प्रकृते किम् उच्यते नादाः अभिव्यञ्जकाः एते नादाः किं कुर्वन्ति श्रोत्रस्य संस्कारं कुर्वन्ति श्रोत्रसंस्कारपक्षः वर्णसंस्कार शब्दसंस्कारपक्षः इति पक्षद्वयं वर्तते श्रोत्रसंस्कारः स्वीक्रियते तत्र अयं संस्कारः स्मृतिहेतुसंस्कारः नास्ति अयं संस्कारः स्मृतिहेतुसंस्कारः नास्ति वर्ण अभिव्यञ्जकाः संस्काराः स्मृतिहेतुसंस्कारः आत्मनि जायते इति अङ्गीकर्तव्यं खलु एवं स्मृतिहेतुसंस्कारः आत्मनि जायते तत्र एवञ्च श्रोत्रेषु नादैः जायमानाः ये संस्काराः वर्ण उपलब्धिहेतवः वर्णस्मृतिहेतवः न वर्ण उपलब्धिहेतवः तैरेव संस्कारैः स्फोटस्य अभिव्यक्तिर्भवतु मया तु नूतनसंस्कारः न कल्प्यते इति सत्येन पृष्टं तदयुक्तं तेषां क्षणिकत्वात् एते संस्काराः क्षणिकाः तत्तन्नादजन्याः संस्काराः क्षणिकाः तत्तत्क्षणे तत्र वर्ण उपलब्धिं जनयन्ति न हि आद्यवर्णोपलब्धि हेतु संस्कारः अन्त्यवर्णश्रवणवेलायाम् अवतिष्ठते प्रथमवर्ण हेतुभूत संस्कारः नादजन्यः अन्तिमवर्ण उपलब्धिकालपर्यन्तं न तिष्ठति भवतां तु किं कर्तव्यं भवतां मते सर्वे संस्काराः मिलिताः सहिताः सन्तः स्फोटम् अभिव्यञ्जन्ति इति वक्तव्यं तावत्पर्यन्तम् एते संस्काराः न सन्ति किल यदि अवतिष्ठते ततः विसर्जनीयश्रवणवेलायामपि गकारश्रवणम् अनुवर्तेत प्रथम श्रोत्रसंस्कारः यदि अनुवर्तेत तर्हि विसर्जनीयश्रवणकालेपि प्रथम गकार अनुभव हेतुभूतः संस्कारः प्रथम गकार अनुभव हेतुभूतः संस्कारः तदानीम् उपलभ्येत तदानीम् अस्तीति कृत्वा गकारः तदानीमपि उपलभ्येत तस्मात् क्षणभङ्गिनः ते संस्काराः श्रोत्रसंस्काराः अतः न तेषां संहत्य स्फोटाभिव्यञ्जकत्वं भवेत् ते संस्काराः संहताः न भवन्ति क्षणिकाः ते भवतां मते तु संहत्य स्फोट अभिव्यञ्जकत्वं स्वीकर्तव्यं वर्तते प्रत्येक अभिव्यक्तौ च उत्तरोत्तरेषाम् अनर्थकत्वम् इत्युक्तं न एकैव संस्कारः सर्वान् एकैव संस्कारः स्फोट अभिव्यञ्जकः इत्युक्तौ तर्हि उत्तरोत्तर संस्काराणां वैयर्थ्यं भवति यदि एक एव संस्कारः स्फोट अभिव्यञ्जकः तर्हि उत्तरोत्तर संस्काराः व्यर्थाः भवेयुः अतः सहितानामेव संस्काराणां स्फोट अभिव्यञ्जकत्वं वक्तव्यं तच्च साहित्यं श्रोत्र संस्काराणां नास्त्येव श्रोत्रे ये संस्काराः भवन्ति तेषां संस्काराणां तत् साहित्यं नास्त्येव अथवा ध्वनि संयोग एव श्रोत्र संस्कारः नान्यः तत्र वदति ध्वनि संस्कारः एव श्रोत्र संस्कारः नान्यः इति उच्यते ध्वनि संस्कारः एव श्रोत्र संस्कारः नान्यः तस्य च विस्पष्टमेव भङ्गुरत्वं गत्वरत्वात् ध्वनीनां तत्र वदति श्रोत्र संस्कारो नाम कश्चन अतिरिक्तः संस्कारो नास्ति सिद्धान्ति वदति श्रोत्र संस्कारो नाम कश्चन अतिरिक्तः संस्कारः वर्तते इति भवता उक्तं किल श्रोत्र संस्कारो नाम कश्चन अतिरिक्तः संस्कारः नास्त्येव कुतः ध्वनि संयोग एव श्रोत्र संस्कारः ध्वनीनां
तत्र श्रोत्रस्य यः संयोगः वर्तते अयमेव श्रोत्रसंस्कारः तदपेक्षया अतिरिक्तः श्रोत्रसंस्कारः इति कश्चन नास्ति अतः श्रोत्रसंस्कारम् आदाय ते एव संस्काराः स्फोट अभिव्यञ्जकाः इति कथनम् अयुक्तम् कुतः ध्वनीनां गत्वरत्वात् इत्युक्तम् तत्र ध्वनिसंयोगाः क्षणिकः ध्वनयः गत्वराः गत्वराः नाम तत्र गमनशीलाः अत्यन्तं त्वरया गच्छन्ति क्षणिकाः इत्यर्थः गत्वरत्वात् ध्वनीनां तर्हि ध्वनीनां गत्वरत्वात् ध्वनिसंयोगाः भिन्नभिन्नाः भवन्ति तैः ध्वनिसंयोगैः वर्णाः उपलभ्यन्ते तैः उपलभ्यन्ते तस्मात् अन्ये स्थायिनः संस्काराः कल्प्याः अतः अन्ये स्थायिनः संस्काराः कल्प्याः तथा वर्णातिरिक्तः शब्दः कल्प्य इति बहु अप्रमाणकम् आपन्नम् पश्यन्तु अस्माभिः ये संस्काराः स्मृतिहेतवः स्वीक्रियन्ते तद्भिन्नाः श्रोत्रसंस्कारास्तु अस्माभिः न स्वीक्रियन्ते एव ध्वनिसंयोगा एव तत्र तत्स्थाने स्वीक्रियन्ते तदपेक्षया भिन्नाः संस्काराः स्थायिनः कल्प्याः तथा वर्णातिरिक्तः शब्दः कल्प्यः वर्णातिरिक्तः कश्चन स्फोटः कल्पनीयः मत्पक्षे तु दृढस्मृति विपरिवर्तिनां वर्णानां वाचकत्वात् न किंचित् ऊनं दृढ़ा या स्मृतिः तद्विपरिवर्तिनां तद्विषयभूतानां वर्णानां वाचक दृढस्मृति अपेक्षितः तत्र देवदत्तः इति शब्दः प्रयुज्यते इति मन्यताम् तत्र तकारस्य श्रवणकाले दकारस्य एकारस्य वकारस्य अकारस्य च सर्वस्य विस्मरणं भवति चेत् न केवलं स्मरणं दृढस्मरणम् अपेक्षितम् एतस्य इदं स्मरणं तावत् निश्चयात्मकं भवेत् तत्र देवदत्तः इत्यत्र मध्ये अकारः अस्ति वा मध्ये वकारः अस्ति इति संशयः भवति चेत् प्रयोजनं नास्ति ननु युगपत् स्मर्यमाणानाम् आचार्य अत्र विपरिवर्तिनाम् इति किमर्थं विपरिवर्तिना विषयभूतानाम् इत्येव अर्थः प्राचीनभाषा तत्र विपरिवर्तनं नाम तत्र विषयभूतानाम् इति उच्यते तत्र विपरिवर्तित्वं विषयत्वं च किञ्चित् भिन्नं सततं विषयभूतत्वं विपरिवर्तित्वं सततं विषयत्वं विपरिवर्तित्वम् इति उच्यते ननु युगपत् स्मर्यमाणानां वाचकत्वे युगपत् स्मर्यमाणानां गकारादीनां वाचकत्वं यदि स्वीक्रियते तर्हि व्युत्क्रमेण उच्चारणं क्रियतां तदानीमपि वाचकत्वं भवतु वर्णानां तत् क्रमस्यापि अङ्गत्वात् इति कः पुनः क्रमः अङ्गं वर्णानां क्रमः अपि अङ्गम् इत्युक्तं तत्र उच्यते वर्णाः विभवः तत्र कः क्रमः अस्ति वर्णाः विभवः नित्याः तेषां कः पुनः क्रमः अङ्गं न हि वर्णानां विभूनां नित्यानां च स्वरूपतः क्रमवत्वं ज्ञायते वा न प्रतीतिक्रमः ज्ञानक्रमः स्वीक्रियते न स्मृतिरूपायास्तस्याः एकत्वात् तत्र स्मृतिरूपायाः तस्याः एकत्वात् एवं तर्हि ध्वनिक्रमः यो वर्णेषु आरोपितः प्रतिभासते सः अङ्गमिति आदोषः ध्वनिक्रमः एवमेव भवति यः वर्णेषु आरोपितः यः ध्वनिक्रमः सः ध्वनीनां क्रमः वर्तते सा वर्णेषु आरोप्यते वर्णानां क्रमः न भवति तस्मात् व्यञ्जकानां ध्वनीनां क्रमेण व्यङ्ग्येषु वर्णेषु समारोपितेन तद्वन्तः स्मर्यमाणा वर्णा वाचकः नान्यः शब्दोऽस्ति इति सिद्धम् तस्मात् व्यञ्जकानां ध्वनीनां क्रमेण व्यञ्जकाः ये ध्वनयः तेषां क्रमेण व्यङ्ग्येषु वर्णेषु समारोपितेन तद्वन्तः स्मर्यमाणाः तत्र क्रमस्तावत् आरोपितः वर्णेषु आरोपितः आरोपितक्रमविशिष्टाः वर्णाः स्मर्यन्ते ते वाचकाः अतः एतदपेक्षया अन्यः शब्दः नास्ति इति अत्र स्फोटविषये एकः श्लोकः वार्तिके अन्ते वर्तते
किमर्थं स्फोटखण्डनम् अस्माभिः क्रियते इति सः श्लोकः व्याख्याने अस्ति वा इति पश्यामि व्याख्याने नास्ति अस्ति मन्ये अ? अबोधदहनोद्भूत तदेव खलु प्रसिद्धश्लोकः अबोध न न दहनोद्भूतस्फोटरूपनिराक्रिया चिकित्सेव कृता शब्दविधां मीमांसकैः न तथा नास्ति कश्चन अनुष्टुप् श्लोकः नास्ति अनुष्टुप् भिन्नश्लोकः अत्र न उपात्तमस्ति अत्र स्फोटवादे अन्ते वार्तिके अयं श्लोकः वर्तते एवं स्फोटस्य निराकरणेन किं लब्धम् इति ऊहबाधादिकं रक्षितमिति पूर्वम् उक्तं किल तत् श्लोकितम् अस्ति अस्तु अथ गौर् इत्यस्य शब्दस्य कोऽर्थः आरोपितेन वर्णः श्लोकं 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 ಇಲ್ಲ ಸರ್ எனக்கு ಸಂದೇಹ ಸರ್ ಆರೋಪಿತೇನ ತದ್ವಂತಹ ಸ್ಮರ್ಯಮಾಣ ವರ್ಣಃ ಆರೋಪಿತೇನ आरोपितः वस्तुतः क्रमः ध्वनिषु वर्तते वर्णेषु क्रमः नास्ति वर्णेषु विद्यमानः क्रमः ध्वनिषु वर्तमानः क्रमः वर्णेषु आरोप्यते अतः आरोपितः यः क्रमः तद्विशिष्टाः वर्णाः वाचकाः इत्युक्तम् अस्तु इदानीं एतावत्पर्यन्तं वाचकविचारः कृतः इतः परं वाच्यविचारः क्रियते पदार्थ अथ गौरित्यस्य शब्दस्य कोऽर्थः इति वाच्यनिरूपण उपक्रमव्याजेन आकृति सद्भावं प्रतिपादयति व्यक्तिः वाच्या न आकृतिरेव वाच्या तर्हि आकृतिः अस्ति इति वक्तव्यं किल आकृतिः अस्ति इति उच्यते चेत् को लाभः सम्बन्धो नित्यः भविष्यति शब्दो नित्यः अर्थ आकृतिः नित्या तयोः सम्बन्धः अपि नित्यः इति वक्तुं शक्यते इति आशयः न हि असत्याम् आकृतौ व्यक्तिभिः शब्दस्य अपौरुषेय सम्बन्धः सिद्ध्यति अपौरुषेयो नाम नित्यः आकृतिः यदि नास्ति तर्हि व्यक्तयः एव भविष्यन्ति व्यक्तयस्तु अनित्याः अनित्याभिः व्यक्तिभिः शब्दस्य अपौरुषेय सम्बन्धः न सिद्ध्यति तासाम् अनित्यत्वात् उपलक्षणस्यापि नित्यस्य अभावात् आकृत्यभावे उपलक्षणस्यापि नित्यस्य अभावे अभावात् आकृत्यभावे तत्र व्यक्तयः अनित्याः सर्वासां व्यक्तीनाम् उपलक्षणभूतं किञ्चित् नित्यं वस्तु वक्तव्यं तदपि नास्ति आकृतिः अस्ति किल आकृत्या उपलक्षिताः व्यक्तयः अर्थाः आकृतिः नित्या इति चेत् तत्र उच्यते आकृतिः भवता न स्वीक्रियते आकृतिस्तु भवता न स्वीक्रियते उपलक्षणं किमपि नित्यं नास्ति इति वदति तस्माद् आकृतिरस्ति इति अस्ति नास्ति इति विचार्यते साधिते तु तत्सद्भावे आकृतिः अस्ति इति यदि साध्यते तर्हि शब्दाभिधेया सैव इति आकृत्यधिकरणे तृतीयपादे उच्यते इति इदम् आकृति साधनम् अपि मुख्यमस्ति तत्र बौद्धमत अनुवादः खण्डनञ्च वर्तते बौद्धाः आकृतिम् अतिरिक्तां न स्वीकुर्वन्ति स्वलक्षणमेव परमार्थं मन्यमानाः स्वलक्षणं नाम स्वेन लक्ष्यते इति लक्ष्यते व्यावर्त्यते स्वेनैव लक्ष्यते स्वभिन्नस्य अपेक्षा नास्ति इत्यर्थः नाम घटपटादिकं नैयायिकादिमते घटः इतरभिन्नः घटत्वात् इत्युच्यते वा न वा घटः इतरभिन्नः घटत्वात् इत्युच्यते नैयायिकादिमते तत्र नैयायिकादिमते तत्तज्जातिः इतरव्यावर्तिका इति स्वीकृतं बौद्धाः वदन्ति जातिरेव नास्ति तर्हि कथं व्यावर्त्यते इति चेत् स्वलक्षणम् इदानीन्तनकाले वदन्ति किल तत्र सर्वेषामपि जनानाम् एकैकं किं भवति वैशिष्ट्यं वर्तते एकैकं वैशिष्ट्यं वर्तते तद्वैशिष्ट्यं तावत् अस्माभिः सर्वकारजनैः स्थाप्यते इति सर्वकारः वदति यूनिक् ऐडेण्टिफिकेशन् इति उच्यते किल
सर्वेषामपि पृथक् वर्तते, तदेव आधार कार्ड इति स्थाप्यते। तद्वत् सर्वेषां वस्तूनां तत्र किं भवति, किमपि कोऽपि विशेषः वर्तते, अयमेव विशेषः तत्र व्यावर्तकः। किमर्थं जातिः इति अनुगतधर्मस्य क्रियते इति। तथा हि जातिखण्डनं सम्यक् करोति बौद्धः। पृथक्त्वे व्यक्तितो जातिर्दृश्येत पृथगेव वा अभेदे व्यक्तिमात्रं स्यात् भेदात् चेन्न विरोधतः। जातिः पृथक् अस्ति वा? अस्ति चेत् इयं गौः इदं गोत्वम् इति पृथक् दृश्येत। तत्र बालः वर्तते, पिता बालं स्वीकृत्य इयं गौः इति प्रथमतः दर्शयति, अनन्तरम् अत्र पश्य गोत्वमस्ति इति अनन्तरं प्रदर्शयेद् वा? तथा किमपि नास्ति। पृथक्त्वे व्यक्तितः पृथक्त्वे जातिः पृथगेव दृश्येत, जातिः पृथगेव द्रश्येत। अभेदे व्यक्तिमात्रं स्यात्। यदि जातिव्यक्त्योः अभेदः स्वीक्रियते तर्हि व्यक्तिरेव स्यात्। द्वेधा चेत् न विरोधतः। न एकैव व्यक्तिः जात्यात्मना भासते, व्यक्त्यात्मना भासते इति चेत् तर्हि प्रश्नः, जात्यात्मना भासते व्यक्त्यात्मना भासते इत्येतत् विरोधः कथं भवति? एकमेव वस्तु जात्यात्मना व्यक्त्यात्मना अभेदे व्यक्तिमात्रं स्यात्। द्वेधा चेत् भेदः अभेदश्च स्वीक्रियते। जातिव्यक्त्योः भेदः अभेदश्च स्वीक्रियते इति चेत् तर्हि विरोधः। परस्परविरोधे हि न प्रकारान्तरस्थितिः। नैकतापि विरुद्धानाम् उक्तिमात्रविरोधतः। तत्र अयं घटः चेत् न अघटः, अयम् अघटश्चेत् न घटः, न घटो भवति अघटो भवति इति कथम्? अतः जातिव्यक्त्योः भेदाभेदः न स्वीकर्तव्यः। न हि सैव ततः अन्या च अनन्या च संभवति विरुद्धत्वात् भेदाभेदयोः। सैव ततः अन्या च अनन्या च भवति। जातिः व्यक्तिः जातितः अन्या भवति, व्यक्तिः जातितः अनन्यापि भवति इति वक्तुं न शक्यते। विरुद्धत्वात् भेदाभेदयोः। यदि च भिन्ना जातिः, अस्तु जातिः भिन्ना इति स्वीक्रियेत, सा सर्वगता वर्तते वा, सर्वगता भवति वा, व्यक्तिष्वेव भवति वा? जातिः व्यापिका वा, व्यक्तिमात्र वृत्तिर्वा? न तावत् सर्वगतत्वम् अंतराळे अनुपलब्धेः। जातिः सर्वगता इति स्वीकर्तुं न शक्यते। अंतराळे अनुपलब्धेः तत्र जातिः सर्वगता न भवति। जातिः सर्वगता चेत् अंतराळे जातिः नोपलभ्यते किल? अंतराळे जातिः नोपलभ्यते। सर्वगता चेत् अत्र एकः घटः वर्तते, तत्र एकः घटः अस्ति, मध्ये जातिः उपलभ्यते वा? न। व्यक्तिस्था चेत् जातिः व्यक्तावे वर्तते चेत् व्यक्तौ उत्पन्नायां तस्मिन् देशे प्राग् असति कथं तस्याम् उपलभ्यते? जातिः व्यक्तौ अस्ति इति मन्यता। जातिः व्यक्तौ व्यक्तिस्था, जातिः व्यक्तिस्था इति चेत् तदानीं व्यक्तौ उत्पन्नायां तस्मिन् देशे व्यक्तिः उत्पन्ना, तस्मिन् देशे प्राग् असति, तस्मिन् देशे पूर्वम् अविद्यमाना इयं जातिः कथम् उपलभ्यते? जातिः व्यक्तावेव वर्तते, जातिः सर्वगता नास्ति। इदानीं नूतनः घटः जातः, नूतनः घटः जातः, तस्मिन् घटे पूर्वं जातिः नास्ति। पूर्वं घटः तस्मिन् यदा घटे एव नास्ति तत्र जातिरपि नास्ति। कथम् इदानीं सा जातिः घटे उपलभ्यते? कथम् इदानीं सा जातिः घटे उपलभ्यते? न तावत् तत्र उत्पद्यते। नित्यायाः उत्पत्तेः जातिः, इदानीं घटः उत्पन्नः, तदनन्तरं जातिः उत्पद्यते इति वक्तुं न शक्यते। नित्यायाः उत्पत्त्ययोगात् जातिः नित्या, तस्याः उत्पत्तिः कथं भवति? जातिः नित्या, तस्याः उत्पत्तिः कथं वक्तुं शक्यते? ज्ञातं वा? तत्र इदानीं नूतनः घटः जातः, तदनन्तरं तत्र जातिः उत्पन्ना इति वक्तुं न शक्यते।
न च व्यक्त्यन्तराद् आगच्छति अमूर्तत्वात्। न इदानीं कश्चन घटः जातः वर्तते, अतः अन्यस्मात् घटात् वेगेन आगत्य तत्र प्रविशति, तत् कथं भवति? अमूर्तायाः जातेः गमनं न भवति। मूर्तत्वं नाम क्रियाश्रयत्वम्, अमूर्तत्वं नाम क्रियारहितत्वम्। क्रियारहितायाः जातेः कथं तत्र आगमनं भवति? तथा सति किं भवति? अन्यस्मात् घटात् एतद् घटं प्रति जातिः आगता किल, तस्मिन् घटे घटत्वं गच्छति, एवं किल? अस्माकं हस्ते कश्चन पदार्थः वर्तते, स पदार्थः अन्यस्मै दीयते चेत् अस्माकं हस्ते स पदार्थः न भवति। व्यक्त्यं न च अंशेन आगतांशेन च तत्रैव स्थितेति शक्यं वक्तुं। तत्र किं भवति? एकः अंशः अत्र अस्ति, अन्यः अंशः घटान्तरं प्रति गच्छति इति वदामो वा इति चेत् निरंशत्वादि जातेः अवयवाः सन्ति किं? निरंशत्वम् इत्युच्यते। जातेः अवयवाः न सन्ति। एवं व्यक्तिनाशे न च तत्रैव पश्चात् अवस्थिता अनुपलब्धेः। सरि, अस्तु। इदानीं व्यक्तिः जातिमती इति स्वीक्रियता। व्यक्तिर्नष्टा, तत्र जातिः कुत्र गता? जातिः अस्ति वा न वा? अस्ति। अस्ति इति वक्तुं न शक्यते, उपलब्धिर्नास्ति। तत्र घटो नष्टः, तदनन्तरं घटत्वं दृश्यते वा? तत्र न दृश्यते। अतः तत्र न विनष्टा इति वक्तुं शक्यते वा? नित्यत्वात् विनाशः अपि वक्तुं न शक्यते। ज्ञातं वा? न च अन्यत्र याति, तथा नास्ति। कश्चन घटः, तत्र घटत्वजातिः आसीत्, घटो नष्टः, इयं जातिः पुनः गता, अन्यत्र स्वस्थानं प्रति गता च। अमूर्तत्वात् तदपि वक्तुं न शक्यते। अमूर्तत्वात् पुनर्गमनं नास्ति। व्यक्त्यन्तरे च पूर्वमेव अवस्थिता जातिरिति पुनः प्रवेशे द्विगुणा उपलभ्यते। अयं घटो नष्टः, तद्घटत्वं पुनः पूर्वघटं प्रति गतं। पूर्वघटं प्रति घटद्वयमस्ति। एकस्मिन् घटे घटत्वं नष्टं, घटो नष्टः, एकः घटः नष्टः। तद्घटत्वं किं करोति? पूर्वस्मिन् घटे पुनः गच्छति, पूर्वस्मिन् घटे पुनः गच्छति इति यदि स्वीक्रियते तर्हि द्विगुणा उपलभ्येत। अयं घटः द्विगुणा उपलभ्येत। पूर्वमेव तस्मिन् घटे घटत्वम् उपलब्धम्। इदं घटत्वं तावत् आश्रयरहितं तत्र गतं, द्विगुणा उपलभ्येत। यथाहुः नायाति न च तत्रासीत् अस्ति पश्चान्न चांशवत् जहाति पूर्वं नाधारम् अहो व्यसन संततिः। अत्यन्तं सूक्ष्मतया बौद्धैः इदं पद्यं रचितं। तत्र न आयाति, घटे जातिः न आयाति, न च तत्र आसीत्, पूर्वं तत्रैव आसीत् वक्तुं न शक्यते। पूर्वं घटत्वं नोपलभ्यते। घट निर्माणात् पूर्वं घटः नोपलभ्यते। न च अस्ति पश्चात् न च अस्ति, घटत्वम् अनन्तरम् अस्ति इति वक्तुं न शक्यते। न च अंशवत्, घटत्वं तावत् अवयवी नास्ति, अवयवशः अस्ति नास्ति इति वक्तुं न शक्यते। जहाति पूर्वं नाधारं, पूर्वम् आधारं त्यक्त्वा गच्छति इत्यपि वक्तुं न शक्यते। पूर्वं घटं त्यक्त्वा घटत्वम् अन्यत्र घटे गच्छति इत्यपि वक्तुं न शक्यते। अहो व्यसनसन्ततिः इति। तर्हि एतत् सर्वम् अनुक्तोपलङ्घनमेव खलु? कुतः उच्यतां? तर्हि जातिः कथम् अस्ति इति उच्यतां। तदन्यत्, परन्तु सिद्धान्तिना स्थाप्यते। परन्तु सिद्धान्तग्रन्थेषु अनया रीत्या कुत्रापि नोक्तं खलु? अनेन उक्तं सिद्धान्तके सर्वेषु घटेषु घटत्वम् अस्ति इत्युक्तमस्ति। तद् अस्माभिः विविच्य प्रश्नः क्रियते। भेदो वा अभेदो वा किमपि वक्तव्यं किल भवता? प्रश्नस्तु समीचीनः, समाधानं वदति। पश्यतु, व्यक्तौ च वर्तमानां यदि एकस्यां व्यक्तौ कार्त्स्नेन वर्तेत व्यक्त्यन्तरेषु न स्यात्। वर्तमाना इति पंक्ति स्यात्। व्यक्तौ यदि जातिः अस्ति, यदि एकस्यां व्यक्तौ कार्त्स्नेन वर्तेत, एकस्यां व्यक्तौ कार्त्स्नेन वर्तते। वेदान्तसूत्रमस्ति किल, कृत्स्न प्रसक्तिः
निरवयवत्व शब्दकोपो वा इत्यस्ति किल। इदं सूत्रं जातिविषयेपि योजितं वेदान्तदेशिकैः। जातिविषयेपि अयं प्रश्नः भवति। यत्र पश्यामः व्यक्तौ जातिः वर्तते। यदि एकस्यां व्यक्तौ कार्त्स्न्येन वर्तेत, एकस्यां व्यक्तौ कार्त्स्न्येन यदि भवति तर्हि इयं जाति अन्यत्र व्यक्तौ न स्यात्, अन्यत्र व्यक्तौ न स्यात्। न हि एका सति युगपत् अनेकत्र कार्त्स्न्येन वर्तितुं शक्नोति। इयम् एका न हि एका सति, इयम् एका व्यक्तिः, एका जातिः युगपत् अनेकत्र कार्त्स्न्येन कथं भवितुमर्हति। इदानीं वयम् अस्मान् स्वीकुर्वन्तु, वयं भवामः, तत्र परिमिते देशे वयम् उपविशामः। तत्र किं भवति, परिमिते देशे वयम् उपविशामः, कार्त्स्न्येन अस्माकं शरीरं तत्र उपविशति। तत्र देशे विभागं करोतु। एतत् उदाहरणं मास्तु। एकः पर्वतः वर्तते, तिरुमलपर्वतः वर्तते इति मन्यताम्। तिरुमलपर्वतः तिरुपतिक्षेत्रेपि अस्ति, पार्श्वनगरेपि वर्तते। महान् पर्वतः किल, तत्र पार्श्वनगरेपि वर्तते इति मन्यते। तत्र तिरुपतौ पूर्णतया अयं पर्वतः यदि तिष्ठति तर्हि अन्यत्र पूर्णतया स्थातुं न शक्नोति। अन्यत्र चन्द्रगिरिनगरे पूर्णतया यदि तिष्ठति तर्हि तिरुपतौ पूर्णतया न तिष्ठति, एवं किल। अतः जातिः एकत्र पूर्णतया तिष्ठति चेत् अन्यत्र पूर्णतया स्थातुं न शक्नोति। तदेव वदति, न हि एका सति युगपत् अनेकत्र कार्त्स्न्येन वर्तितुं शक्नोति, न च अवयवशः वर्तते निरवयवत्वात्। श्लोकव्याख्यानम्। अवयवशः वर्तते वा न निरवयवत्वात्। कथञ्च नानाविधासु अतीत अनागत वर्तमानासु व्यक्तिषु अवयवशः वृत्तिः सम्भाव्येत। केचन घटाः अतीताः, केचन घटाः अनागताः, केचन घटाः वर्तमानाः। तेषु घटेषु अवयवशः घटत्वम् अस्ति इति कथं वक्तुं शक्यते। अवयवशः स्थितिः नाम एवं उदाहरणम् एवं वदामि। एकः घटः अवयवशः एकस्मिन् स्थले वर्तते। इदं पर्वतदृष्टान्तः मया उक्तः किल। अयं पर्वतः अवयवशः चन्द्रगिरौ वर्तते, अवयवशः तिरुपतिक्षेत्रे वर्तते, वक्तुं शक्यते। परन्तु अतीत अनागत पदार्थेषु अवयवशः वृत्तिः कथं वक्तुं शक्यते। अयं पर्वतः तत्र अतीते कस्मिंश्चित् पदार्थे अवयवशः वर्तते। एकः अवयवः अतीतपदार्थे वर्तते, एकः अवयवः अनागतपदार्थे वर्तते इति कथं वक्तुं शक्यते इति। व्यक्तौ च वर्तमान इह प्रत्ययम् अनुभवेत्। अतीत इदम् एकं गोत्वम् अतीत अनागत घटेषु गोषु वर्तते चेत् इह गोत्वम् इति प्रत्ययः कथं भवति। व्यक्तौ च वर्तमाना जातिः इह प्रत्ययं कथम् अनुभवेत्। इह इति कथं वक्तुं शक्यते। इह इत्यस्य तु अस्मिन् देशे इत्यर्थः। अयं देशः कः, अतीतदेशः, अनागतदेशः, वर्तमानदेशः। इह इति कथं वक्तुं शक्यते। अतीतादिषु इदानीम् इह दशरथे राजत्वं वर्तते इति वयं ब्रूमो वा। दशरथस्तु गतः इति। रचेः गोत्वमिति कस्यचित् प्रतीतिरस्ति, किन्तु इयं गौरिति पश्यतु। इयं गौः, इह गोत्वमिति प्रतीतिः नास्ति। अथवा व्यक्तौ च वर्तमाना इति पङ्क्तेरर्थः अयं। तत्र व्यक्तौ गोत्वम् अस्ति चेत् इह गवि गोत्वम् इति व्यवहारः स्यात्, परन्तु तथा व्यवहारः नास्ति। इयं गौः इत्येव व्यवहारः वर्तते। अथ व्यक्तेः आत्मैव जातिः न तदाधारं वस्तुन्तरमिति चेत् तत्र उच्यते व्यक्तेः आत्मैव जातिः। व्यक्तेः आत्मा जातिः नाम व्यक्त्यपेक्षया जातिः भिन्ना नास्ति इति यदि उच्यते तर्हि प्रश्नः नैवं युक्तं। नानाभूतानाम् अनित्यानां व्यावृत्तस्वभावानाम् एकरूपा नित्या अनुवृत्तस्वभावः च जातिरात्मा स्यात्
त्रैलोक्यसङ्करप्रसङ्गात् घटाः नानाभूताः अनित्याः परस्परं व्यावृत्तस्वभावाः नाम भिन्नस्वभावाः तेषाम् एकरूपा नित्या घटाः अनित्याः जातिस्तु नित्या अनुवृत्तस्वभावा एते सर्वे घटाः व्यावृत्तस्वभावाः जातिस्तु अनुवृत्तस्वभावः कथम् एतादृश जातिः आत्मनः स्यात् त्रैलोक्यसङ्करप्रसङ्गात् त्रैलोक्यसङ्करः भवति त्रैलोक्यं नाम त्रिलोकी एव त्रैलोक्यं त्रयः लोकाः इत्येव अर्थः न च प्रमाणमपि किञ्चित् आकृतिसद्भावे सम्भवति आकृतिः अस्ति तत्र किमपि प्रमाणं नास्ति प्रत्यक्षं नास्ति जातिः स्वविषयं ज्ञानं जनयति नित्यत्वाभ्युपगमात् जातिः नित्या इति त्वया स्वीकृतं स्वविषयकं ज्ञानं नित्यानां सर्वार्थक्रियासु असामर्थ्यात् नित्यपदार्थानाम् अर्थक्रियासु असामर्थ्यं वर्तते जातिर्नित्या जातिः स्वविषयकं प्रत्यक्षं न जनयति नित्यानाम् अर्थक्रियासु सामर्थ्यं नास्ति अर्थक्रिया नाम साफल्यं अर्थक्रियासु अर्थक्रिया नाम प्रयोजनं प्रयोजनेषु नित्यानां सामर्थ्यं नास्ति इति तेषाम् आशयः तदेव वदति न च अचनकस्य विषयत्वं सम्भवति तल्लक्षणत्वाद् विषयत्वस्य इदं बौद्धमतं हेतुत्वेव तद्युक्तं ज्ञानाकारार्पणक्षमम् इति पूर्वमुक्तं स्मारयति श्वः वदामः श्वः पश्य तत्र स्फोटवादान्ते यद्वा प्रत्यक्षतः पूर्वं क्रमज्ञातेषु यत्परं समस्तवर्णविज्ञानं तदर्थज्ञानकारणम् इति श्लोकः प्रकाशव्याख्यायां लिखितमस्ति एवं वा परन्तु तत्र वार्तिकं दृष्ट्वा अहं वदामि तदेव अस्तु